ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ವರಹ ಸ್ವಾಮಿ ಕೃಪೆ ನಮ್ಮ ಮೇಲೆಲ್ಲ ಇರಬೇಕು ಅಂದ್ರೆ ದಿನಕ್ಕೊಂದ್ಬಾರಿನ ಈ ಮಂತ್ರನ ಎಲ್ಲರೂ ಕೇಳಲೇಬೇಕು ಆ ಮಂತ್ರ ಯಾವುದು ಅಂತ ಕೇಳೋಣ ಬನ್ನಿ ಸ್ವತಾ ದ್ರವ್ಯಾಯ ಸರ್ವಕೃತವೇ ಕ್ರಿಯಾತ್ಮನೇ ವೈರಾಗ್ಯ ಭಕ್ತ್ಯಾತ್ಮ ಜರ್ಯಾನುಭಾವಿತ ಜ್ಞಾನಾಯ ವಿದ್ಯಾ ಗುರವೇ ನಮೋ ನಮಃ नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावित विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मजर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावित विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः नमो नमस्ते अखिलयन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने वैराग्यभक्त्यात्मचर्यानुभावितज्ञानाय विद्यागुरवे नमो नमः ನಮೋ ನಮಸ್ತೆ ದೇವತಾ ದ್ರವ್ಯಾಯ ಸರ್ವಕೃತವೇ ಕ್ರಿಯಾತ್ಮನೇ ಭಕ್ತ್ಯಾತ್ಮ ಜರ್ಯಾನುಭಾವಿತ ಜ್ಞಾನಾಯ ವಿದ್ಯಾಗುರವೇ ನಮೋ ನಮಃ ಈ ಮಂತ್ರನ ನೀವು ದಿನ ಕೇಳ್ತಾ ಇದ್ರೆ ಪಠಿಸ್ತಾ ಇದ್ರೆ ಖಂಡಿತ ಒಳ್ಳೆಯದಾಗುತ್ತೆ ಎಲ್ಲರಿಗೂ ವರಹ ಸ್ವಾಮಿ ಇರಲಿ ಥ್ಯಾಂಕ್ ಯು